अथ 14 सर्गः। समुहूर्तमिव ध्यात्वा मनसा चाधिगम्यताम् अवप्लुतो महातेजाः प्राकारम् तस्य वेश्मनः स तु संहृष्ट सर्वाङ्गः प्राकारस्थो महाकपिः पुष्पिताग्रान् वसन्तादौ ददर्श विविधान् द्रुमान् सालानशोकान् भव्यांश्च चम्पकांश्च सुपुष्पितान् उद्दालकान् नागवृक्षांश्चूतान् कपिमुखानपि तथाम्रवणसम्पन्नान् लताशतसमन्वितान् ज्यामुक्त इव नाराचः पुप्लुवे वृक्षवाटिकाम् सप्रविश्य विचित्रान् ताम् विहगैरभिनादिताम् राजतैः काञ्चनैश्चैव पादपैः सर्वतो वृताम् विहगैर्मृगसङ्घैश्च विचित्राम् चित्रकाननाम् उदितादित्यसङ्काशाम् ददर्श हनुमान् बली वृताम् नानाविधैर्वृक्षैः पुष्पोपगफलोपगैः कोकिलैर्भृङ्गराजैश्च मत्तैर्नित्यनिषेविताम् प्रहृष्टमनुजाम् काले मृगपक्षिमदाकुलाम् मत्तबर्हिणसङ्घुष्टाम् नानाद्विजगणायुताम् मार्गमाणो वरारोहाम् राजपुत्रीमनिन्दिताम् सुखप्रसुप्तान् विहगान् बोधयामास वानरः उत्पतद्भिर्द्विजगणैः पक्षैर्वातैः समाहताः अनेकवर्णा विविधा मुमुचुः पुष्पवृष्टयः पुष्पावकीर्णः शुशुभे हनूमान्मारुतात्मजः अशोकवनिका मध्ये यथा पुष्पमयो गिरिः दिशः सर्वाभिधावन्तम् वृक्षखण्डगतम् कपिम् दृष्ट्वा सर्वाणि भूतानि वसन्त इति मे निरे वृक्षेभ्यः पतितैः पुष्पैरवकीर्णाः पृथग्विधैः प्रराजवसुधा तत्र प्रमदेव विभूषिता तरस्विना ते तरवस्तरसा बहुकम्पिताः कुसुमानि विचित्राणि ससृजुः कपिना तदा निर्धूतपत्रशिखराः शीर्णपुष्पफलद्रुमाः निक्षिप्तवस्त्राभरणा धूर्ता इव पराजिताः हनूमता वेगवता कम्पितास्तेन गोत्तमाः पुष्पपत्रफलान्याशु मुमुचुः फलशालिनः विहङ्गसङ्घैर्हीनास्ते स्कन्धमात्राश्रयाद्रुमाः बभूवुरगमाः सर्वे मारुतेन विनिर्धुताः विधूतकेशी युवतिर्यथा मृदितवर्णका निपीतशुभदन्तोष्ठीनखैर्दन्तैश्च विक्षता तथा लाङ्गूलहस्तैस्तु चरणाभ्याम् च मर्दिता तथैवाशोकवनिका प्रभग्नवनपादपा महालतानाम् दामानि व्यधमत्तरसा कपिः यथा प्रावृषिवेगेन मेघजालानि मारुतः स तत्र मणिभूमीश्च राजतीश्च मनोरमाः तथा काञ्चन भूमीश्च विचरन् ददृशे कपिः वापीश्च विविधाकाराः पूर्णाः परमवारिणा महार्हैर्मणिसोपानैरुपपन्नास्ततस्ततः मुक्ता प्रवालसिकता स्फाटिकान्तरकुट्टिमाः काञ्चनैस्तरुभिश्चित्रैस्तीरजैरुपशोभिताः बुद्धपद्मोत्पलवनाश्चक्रवाकोपशोभिताः नत्योहरुतसङ्घुष्टा हंससारसनादिताः दीर्घाभिर्द्रुमयुक्ताभिः सरिद्भिश्च समन्ततः अमृतोपमतोयाभिः शिवाभिरुपसंस्कृताः लताशतैरवतताः सन्तानकुसुमावृताः नानागुल्मावृतवनाः करवीरकृतान्तराः ततोऽम्बुधरसङ्काशम् प्रवृद्धशिखरम् गिरिम् विचित्रकूटम् कूटैश्च सर्वतः परिवारितम् शिलागृहैरवततम् नानावृक्षसमावृतम् ददर्श कपिशार्दूलो रम्यम् जगति पर्वतम् ददर्श च नगात्तस्मान्नदीम् निपतिताम् कपिः अङ्कादिवसमुत्पत्य प्रियस्य पतिताम् प्रियाम्
जले निपतिताग्रैश्च पादपैरुपशोभिताम् वार्यमाणामिव क्रुद्धाम् प्रमदाम् प्रियबन्धुभिः पुनरावृत्ततो याम् च ददर्श स महाकपिः प्रसन्नामिव कान्तस्य कान्ताम् पुनरुपस्थिताम् तस्या दूरात् स पद्मिन्यो नानाद्विजगणायुताः ददर्श कपिशार्दूलो हनूमान् मारुतात्मजः कृत्रिमाम् दीर्घिकाम् चापि पूर्णाम् शीतेन वारिणा मणिप्रवरसोपानाम् मुक्तासिकतशोभिताम् विविधैर्मृगसङ्घैश्च विचित्राम् चित्रकाननाम् प्रासादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणा काननैः कृत्रिमैश्चापि सर्वतः समलङ्कृताम् ये केचित्पादपास्तत्र पुष्पोपगफलोपगाः सच्छत्राः सवितर्दीकाः सर्वे सौवर्णवेदिकाः लताप्रतानैर्बहुभिः पर्णैश्च बहुभिर्वृताम् काञ्चनीम् शिंशपामेकाम् ददर्श स महाकपिः वृताम् हेममयीभिस्तु वेदिकाभिः समम् ततः सोपश्यद्भूमिभागांश्च नगप्रस्रवणानि च सुवर्णवृक्षानपरान् ददर्श शिखिसन्निभान् तेषाम् द्रुवाणाम् प्रभया मेरोरिव महाकपिः अमन्यत तदा वीरः काञ्चनोऽस्मीति सर्वतः तान् काञ्चनान् वृक्षगणान् मारुतेन प्रकम्पितान् किङ्किणीशतनिर्घोषान् दृष्ट्वा विस्मयमागमत् सुपुष्पिताग्रान् रुचिराम् तरुणाङ्कुरपल्लवान् तामारुह्य महावेगः शिंशपाम् पर्णसंवृताम् इतो द्रक्ष्यामि वैदेहीम् रामदर्शनलालसाम् इतश्चेतश्च दुःखार्ताम् सम्पतन्तीम् यदृच्छया अशोकवनिका चेयम् दृढम् रम्या दुरात्मनः चन्दनैश्चम्पकैश्चापि बकुलैश्च विभूषिता इयम् च नलिनी रम्या द्विजसङ्घनिषेविता इमाम् सा राजमहिषी नूनमेष्यति जानकी सा रामा राजमहिषी राघवस्य प्रिया सती वनसञ्चारकुशला ध्रुवमेष्यति जानकी अथवा मृगशावाक्षी वनस्यास्य विचक्षणा वनमेष्यति साद्येह रामचिन्ता सुकर्षिता रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासरता नित्यमेष्यते वनचारिणी वने चराणाम् सततम् नूनम् स्पृहयते पुरा रामस्य दयिताचार्या जनकस्य सुता सती सन्ध्याकालमनाश्यामा ध्रुवमेष्यति जानकी नदीम् चेमाम् शुभजलाम् सन्ध्यार्थे वरवर्णिनी तस्याश्चाप्यनुरूपेयमशोकवनिका शुभा शुभायाः पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता यदि जीवति सा देवी ताराधिपनिभानना आगमिष्यति सावश्यमिमाम् शीतजलाम् नदीम् एवम् तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नीम् अवेक्षमाणश्च ददर्श सर्वम् सुपुष्पिते पर्णघने विलीनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 14 सर्गः।